श्री गणेशाय नमः। हरि ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानो मम शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोरध्वातात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्वं चिन्मयः, त्वम् आनन्दमयस्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्ततिष्ठति, सर्वं जगदिदं त्वयि सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽस्नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्त्यो नित्यं। त्वं ब्रह्मा स्वं विष्णुस्वं रुद्रस्वं इन्द्रस्वं अग्निस्वं वायुस्वं सूर्यस्वं चन्द्रमास्वं ब्रह्मभूर्भुवस्वरं गणाधिं पुरमौच्चारिं वर्णादिं सदनन्तरम् अनुस्वारः परतरः अर्धेञ्च तुलसितं तारेण रुद्धम्। एतत्तव मनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धे सैषा गणेशविद्या। गणकऋषिः निःसृद्गायत्री छन्दाः गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्य प्रकृते पुरुषात् पदम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरा। नमो ह्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथर्वशीर्षे यदि ते स ब्रह्म भूयाय कल्पते स सर्वविघ्न बाध्यते स सर्वथा सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायमध्याह्नो दिवसकृतं पापं नाशयति प्रातर्ध्यानो रात्रिं कृतं पापं नाशयति। सायं प्रातःप्रविण्यो अपापो भवति सर्वत्राधीन अपविघ्नो भवति धर्मार्थकामं मोक्षं च विन्दति। इदमथर्वशीर्षं शीर्षाय नदे य यदि मोहादास्यति स पाप्य न भवति सहस्रवर्तनात्। ययं काममधीते तन्तमनेन साधेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यां संजपति स विद्यावान् भवति इत्यर्थवाक्यं। ब्रह्मद्यावरणं विद्यते न विभते कदाचन यो दुर्वाङ्कुर्यजति स वैषणोपमो भवति यो लाजर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति यः साजसमिर्भति स सर्वलभते स सर्वते। अष्टब्राह्मण्या समग्रहीत्वा सूर्यवर्चस्वे भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधौ जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवते य एवं वेद
इत्युपनिषदम् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवासस्तनुर्भिः व्यशेमं देवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिष्टो अरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः।